मत्स्यार्णिकायै अथ ध्यानम् या चर्णी मधुकैटभादिदैत्यदलनी या माहिषोन्मूलिनी या धूम्रेक्षणचर्णमूर्णमथनी या रक्तबीजाशनी शक्तिः शुम्भनिशुम्भदैत्यदलनी या सिद्धिदात्री परा सा देवी नवकोटिमूर्तिसहिता मां पातु विश्वेश्वरी। ओम मध्ये सुधाभिमणिमण्डपरत्नवेदी सिंहासनोपरिगतां परिपीतवर्णां पीतांबरां कनकभूषणमाल्यशोभां देवीं भजामि धृतमुद्गरवैरिजिह्वां। ओमस्य श्री प्रथमचरितस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थम् प्रथमचरित्रजपे विनियोगः। ॐ खड्गम् चक्रगदेषु चापवरिघान् शूलङ्भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमाश्च पाददशकां सेवे महाकालिकां जामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच सावर्णिसूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् राजा पुत्रानि बहुरसान् बहुबुशत्रवो भूपा कोला विध्वंसिनस्तथा तस्य तैरभवद्युद्धम् अतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोला विध्वंसितर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभाग सैस्तदा प्रबलादिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभि कोशो बलञ्चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतः स्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगहनं वनं स तत्र आश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वै पालितं पूर्वमया हीनं पुरं हि तत् मद्वृत्तैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैर्यवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनै अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्वैशीलैस्तै कुर्वद्भिस्सततं व्ययं सञ्चितः सोऽतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः। तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः स पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवयस्तस्य भूपतेः प्रणयोदितं
प्रत्युवाच सतम वैश्यः प्रश्रयावनतो निर्वम। वैश्योवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभि विहीनश्च धनैर्दानैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेमम् अक्षेमं किन्नु साम्प्रतं कथन्ते किन्नु सद्वृत्ता दुर्वृत्ता किन्नु मे सुताः। राजोवाच जैर्निरस्तो भवान् लुब्धै पुत्रदारादिभिर्धनै तेषु किं भवतः स्नेहम् अनुबध्नाति मानसम्। वैश्य उवाच एवमेतद्यथा प्राह भवान् अस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरताङ्गमनः। यैस्सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। किमेतन्नाभियानामि यानन्नपि महामते यत्प्रेम प्रबलं चित्तं द्विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यञ्च जायते करोमि किं जन्नमनस्तेष्वप्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु तौ यथान्यायं यथार्हं तेन संविदम् उपविष्टौ कथा काश्चिच्चक्रतुर्वैश्यपार्थिवौ। राजोवाच भगवन् स्वामहं प्रष्टुमिच्छाम्येकं वदस्वत दुःखाय जन्मे मनसा स्वचित्ताय ततां विना मम त्वं मम राज्यस्य राज्याङ्गेष्वखिलेष्वपि ज्ञानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम। अयं च निकृतः पुत्रैर्दारैर्भृत्तैस्ततोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावपत्यन्तदुःखितौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्केनैतन्महाभाग यन्मोहो ज्ञानिनोरपि ममाश्च च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैव पृथक् पृथक् दिवान्धा प्राणिनः केचित् रात्रावन्धा तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजा सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानञ्च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणाञ्च यत्तेषां तुल्यमन्यत्तथोभयोः। ज्ञानेऽपि सति पश्यैतान् पतगाञ्छावचञ्चुषु कणमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्र साभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेते किं न पश्यसि। तथापि ममतावर्ते मोहगर्ते निपातिता महामायाप्रभावेण संसारस्थितिकारिणः तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामायाहरेश्चैतत् तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये। सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज यत्स्वभावश्च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर। ऋषिरुवाच
नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयता नु मम। देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिद्रां यदा विष्णुर्जगत्ते कारणदीकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ। स नाभिकमले विष्णोऽसितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरिर्नेत्रकृपालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलं तेजसा प्रभु। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वं अक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सा त्वं सावित्री त्वं देवी जननी परा त्वयैव धार्यते सर्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्सन्ते च सर्वदा। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महाश्री। प्रकृतिस्त्वं हि सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्री स्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टि स्त्वं शान्ति शान्तिरेव च। खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमात्वमेव परमेश्वरी। यच्च किञ्चित् क्वचिद् वस्तु सदसदवाखिलात्मके तस्य सर्वस्य जा शक्तिः सा त्वं किं स्तूयसे तदा। यया त्वया जगत्स्रष्टा जगत्पातात्ति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वर। विष्णुशरीरग्रहणम् अहमीशान एव च कारितास्ते यतोऽतस्त्वां कस्तोतुं शक्तिमान् भवेत्। सा त्वमित्थं प्रभावैस्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ। ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ। नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेहि शयनात् ततः स ददृशे च तौ। मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ। समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरि पञ्चवर्षसहस्राणि बाहुप्रहरणो विभु तावप्रतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोऽस्मत्तो प्रियताम् इति केशवम्। श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्याबुभावपि किमन्येन वरेणात्र एतावद्धि वृतं मम। ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमले क्षणः आवां यहि नजत्रोर्वीसरिलेन परिप्लुता।
ऋषिर्वाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयश्णु वदामि ते। इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। ॐ नमश्चण्डिकायै ॐमस्य श्रीमध्वमचरितस्य विष्णुऋषिः ब्रह्मालक्ष्मीर्देवता उष्णीक्षन्दः शाकम्भरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं महालक्ष्मीप्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। ॐमक्षस्रः परशुं गदेषु कुलिशं पद्मधनुःकुण्डिकां दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शनेञ्च दधतीं हस्तैः प्रबालप्रभां सेवे सैभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ नमश्चण्डिकायै ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा महिषेसुराणामधिपे देवानाञ्च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाविभवविस्तरं सूर्येन्द्राग्ननिनेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति। स्वर्गान् निराकृता सर्वे तेन देवगणा भुवि विचरन्ति यथामर्त्या महिषेण दुरात्मना। एतदवः कथितं सर्वम् अमरादिविचेष्टितं शरणं च प्रपन्नास्मो वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रीकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेज सच्चैक्यं समगच्छत। अतीव तेजसकूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयमितिषा जदभूत्साम्भवं तेजस्तेनाजायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनाञ्चकराङ्गुल्यः कौवेरेण च नासिका तस्यास्तु दन्ताः सम्भूता प्राजापत्येन तेजसा नयनत्रितयं यज्ञे तथा पावकतेजसा भ्रुवौ च सन्धयोस्तेज श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्यमुदं प्रापूरमरा महिषार्दिता शूलं शूलाद् विनिष्कृष्य तदौ तस्यैपि नाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यैहुताशनः मारुतो दत्तवांश्चापं वाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद् गजात् कालदण्डाद् यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मीं दिवाकरः
कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्यामलं हारम् अजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरो विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुरीयकरत्नानि समस्ताष्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्डनेकरूपाणि तथा अभेद्यञ्च दंशनं अम्लानपङ्कजाङ्गमालां शिरःशुरसि चापरां दददज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितम् नागहारं ददौ तस्यै धत्तेयपृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानितानादोच्चै साट्टहासं मुहुर्मुः तस्यानादेन घोरेण कृष्णमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत् चक्षुः सकला लोका समुद्राश्च शकम्पिरे चचालवसुधा चेदु सकलाश्च महीधरा जयेति देवाश्च मुदा तामूचु सिंहवाहिनीं दुष्टुभिर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संशुब्धं त्रैलोक्यम् अमरारयः सन्नद्धाखिल सैन्यास्ते समुत्तस्तुरुदायुधा आह किमेतद् इति क्रोधादाहाश्च महिषासुरः अभ्यधावत तं शब्दम् अशेषैरसुरैर्वृतः स ददर्श ततो देवीं व्याप्तलोकत्रयमितिषा पादाक्रान्त्यान्तभुवं किरीटोल्लिखिताम्बरां शोभिताशेषपातालां धनुर्जानिस्वनेनतां दिशो भुजसहस्रेण समन्ताद्व्याप्तसंस्थितां ततः प्रबभृते युद्धं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानि शिक्षुराख्यो महासुरः जुजुधे चामरश्चान्यै चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुद्धतायुधानाञ्च सहस्रेण महाहनु पञ्चाशद्भिश्च नियुतैरसिलोमा महासुर अयुतानां शतैः षड्भिर्वास्कलो जुजुधेरणे गजबाजी सहस्रौघैरनेकैः परिवारितः धृतोरथानां कोट्या च युद्धे तस्मिन्नयुध्यत बिडालाक्षो अयुतानाञ्च पञ्चाशद्भिरथायुतैः जुजुधे संयुगे तत्र रथानां परिवारित अन्ये च तथा अयुतो रथनागहैर्वृता जुजुधुस्संयुगे देव्या सह तत्र महासुरा कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिबालैश्च शक्तिभिर्मुसलैस्तथा जुजुधुस्संयुगे देव्या खड्गैः परशुपट्टिषैः केचिच्च शिक्षुकुशक्ति केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणि अनायस्तानना देवी स्तूयमानासुरर्षिभिः मोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धोधूतसटौ देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विबहुदाशनः निःश्वासान्मोचे यांश्च युद्धमानारणेऽम्बिका त एव सद्यः सम्भूता गणा शतसहस्रशः जुजुधुस्ते परशुभूर्भिन्दिपालासि पट्टिषै नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिता अबाधयन्तपटहान् गणाशङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजहान महासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन
बद्ध्वा चान्यान् अकर्षयत् केचित् द्विधा कृता तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुविशेरते के बेमुश्च केचिद् रुधिरं मुशलेन भृशंहता केचिन्निपातिता भूमौ भिन्ना शूलेन वक्षसि निरंतरा शरौघेन कृता केचिद् रणाजिरे सेनानुकारिणः प्राणान् मुमुचुः स्थितशानना केषाञ्चिद् बाहवाश्चिन्ना छिन्नग्रीवासथा परे शिरांसि पीतुरन्येषाम् अन्ये मध्ये विदारिता विच्छिन्नजङ्घास्तपरे पीतुरुद्व्याङ्महासुरा एकबाहुभक्षिचरणा केचिद्देव्या द्विधा कृता छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिता कबन्धा जुजुधुर्देव्या गृहीतपरमायुधा ननिदृश्चापरे तत्र युद्धे दुर्जलयाश्रिताः कबन्धा छिन्नशिरसः खड्गशक्तिष्टिपानयः तिष्ठतिष्ठेति भाषन्तो देवि मन्ये महासुरा पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा अभवत्तत्र यत्राभूत् स महारणः शोणिदौघा महानद्यः सद्यस्तत्र विशुश्रुवो मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यम् असुराणां तथाम्बिका निन्ने क्षयं यथा बह्निस्तृणदारुमहाशयं स च सिंहो महानादम् उत्सृजन् धूतकेशरः शरीरेभ्यो अमरारीणाम् असूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं तथा सुरैः यथैषां तुतुषुर्देव्या पुष्पवृष्टिमुचो दिवि इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः ॐ नमश्चण्डिकायै। अथ तृतीयोऽध्यायः नमश्चण्डिकायै। ऋषिरुवाच निहन्यमानं तं सैन्यम् अवलोक्य महासुरः सेनानिश्चिक्षुरकोपा जजौ योद्धुम् मथाम्बिकां स देवीं शरवर्षेण बवर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनां चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितं बिव्याधत् चैव गात्रेषु छिन्नधन्वानमाशुगै सच्छिन्नधन्वाविरथो हताशो हतसारथि अभ्यधावत तां देवीं खड्गचर्मधरो सुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सव्ये देवीं प्रतिवेगवान् तस्या खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्याङ्महासुरः ज्याज्ज्वल्यमानं तेजोभिरविबिम्बमिमाम्बरात् दृष्ट्वा तदाप तच्छूलं देवी शूलं ममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजघान गजारूढ चामरस्त्रिरथान्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिका द्रुतं हुङ्काराविहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैस्तदपि साच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरस्थितः बाहुयुद्धेन जुजुधे तेनोच्चैस्तृतशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान् महीं गतौ जुजुधाते अतिसंरब्धौ प्रहारैरतिदारुणैः ततो देवेगात् समुत्पत्य निपत्त च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैः शूर्णयामास चोद्धतं वास्कलं भिन्निपालेन
Marnai stamdam tathandhagam ugrasyam ugravirjanja athaivasya mahasuram trinetratra chulena jagana parameshwari vidalasyasinatayat patayamasa vaishvira durdharam durmukhancho bhau sharair ninne jamakshayam evam sangshiyamane tu susainne mahishasura mahishena sarupena trasayamasatan ganan Kangshitunda Praharena, Kurakshepai Sataparan, Langula Taritangs Chanyan, Shingabhyan Chibidaritan, Vegena Kangshitaparan, Nadena Brahmanenacha, Nishwasa Pavanena Nyan, Pathayamasa Bhutale, Nipatya Pramathanikam, Abhadhavata Sosura, Singham Hantum, Mahadevya Kopan Chakre Tatombika. Sopikopan Mahavirya, Kurakshana Mahitala, Shingabhyang Parvatan Uchang, Shikshepacha Nanadacha, Vega Brahmana Vikshumna, Mahitasya Vashirchata, Langule Nahata Shabdi, Plavayama Sarvata, Dhuta Shringa Vivinnascha, Kanda Kandam Yajurghana, Shwasa Nilasta Shatasho, Nipetur Navaso Chala, Iti krodha samad matam apatantam mahasuram drishtvasa shandika kopam tad vadhaya tadakarot sakshipvatasya vaipasham tang bavandha mahasuram tatyaja mahisham rupam sopi vaddho mahamrithe tadas singho abhavat sadyo javatyasyam vikashirah chinatitavat purushah khadgapani radashyat Tata evasha purusham devi chicheda sayakai Tankhalaka charmana sardham Tata sogun mahagaja Karena cha mahasingham tam chakarsha jagarja cha Karsha tastu karam devi Khalagena nirakrantata Tato mahasuro guyo Mahisham vapurashrita Tathai baksho vayamasa Trailokyam sacharacharam Tata kruddha jagannamata Chandika panamuttamam Papau punash punash chaiva jahasar na lochana nanarda chasura sopi balavirja madodhata vishala bhyancha chikshepa chandikam pratibhudharan sachatan prahitang stena churnayanti sharotkarai ubachatam madodhuta mukharaga kulaksharam devyubacha garja garja kshanamuda Madhu javat vibhamyaham mayatvai hate traiva garijishchandashu devata Rishiruvacha eva muktva samutpatya sarudham tanga mahasuram pade nakramya kankhecha shule leina matadayat tatasopi padakranta stayanija mukhatata ardhanishkranta evati devya viryena samvrata ardhanishkranta evasau Jidhyamano Mahasura Taya Mahasina Devya Shirashchitva Nipatida Tato Haha Kritam Sarvam Daitya Sainyam Nanashatat Praharshancha Parang Jagamuh Sakala Devata Ganaha Tushtu Stam Sura Devim Sahadivair Maharshivi Jagur Gandharva Patayo Nanirtrushchap Saro Ganaha इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वंतरे देवी महात्म्ये महिषासुर वधो नाम तृतीयोऽध्यायः ओम नमः शिवाय